पृथिवी पूता पुनातु मां मुखे शुद्धाचमनीयं समर्पयामि ओं शरणं पवित्रं विततं पुराणेन पूतस्तविदुष्कृतानि पवित्रेण शुद्धेन पूताति पाप्मानमरादिन्दरे गन्धद्वारः दुराधर्षां नित्यपुष्टाङ्गरिविषणीः ईश्वरीयं सर्वभूतानां त्वामेवोपक्वये श्रियं दिव्यश्रीचन्दनं समर्पयामि आयने देवरायणे दूर्वारोहन्तु अथ पुष्पैः पूजयामि ओं केशवाय नमः ओं केशवाय नमः ओं नारायणाय नमः ओं माधवाय नमः ओं गोविन्दाय नमः ओं विष्णवे नमः ओं केशवाय नमः ओं नारायणाय नमः ओं माधवाय नमः ओं गोविन्दाय नमः ओं विष्णवे नमः ओं मधुसूदनाय नमः ओं त्रिविक्रमाय नमः ओं वामनाय नमः ओं श्रीधराय नमः ओं ऋषिकेशाय नमः ओं पद्मनाभाय नमः ओं दामोदराय नमः ओं वासुदेवाय नमः ओं शङ्करजनाय नमः प्रद्युम्नाय नमः ओं अनिरुद्धाय नमः ओं पुरुषोत्तमाय नमः ओं अधोक्षजाय नमः ओं नारसिंहाय नमः ओं अच्युताय नमः ओं जनार्दनाय नमः ओं उपेन्द्राय नमः ओं हरये नमः ओं श्रीकृष्णाय नमः ओं श्रीमहालक्ष्म्यै नमः श्रीदेव्ये नमः ओं भूदेव्ये नमः ओं नीलादेव्ये नमः ओं श्रीखुदादेव्ये नमः ओं श्री अनन्दाय नमः ओं श्री गरुडाय नमः ओं श्रीमते विश्वक्सेनाय नमः ओं श्री वराङ्कुशाय नमः ओं श्रीमते रामानुजाय नमः ओं श्रीमद्वरवरमुनये नमः ओं स्वाचार्येभ्यो नमः ओं पूर्वाचार्येभ्यो नमः ओं समस्तपरिवाराय सर्वदिव्यमण्डलविग्रहाय श्रीमते नारायणाय नमः नानाविधपरिमलपत्रपुष्पाणि समर्पयामि धूपमाघ्रापयामि धूरसि धूर्वधूर्वन्तं धूर्वदिन्योऽस्मान् धूर्वदिदं धूर्वयं वयं धूर्वानस्त्वं देवानामसि मूर्धानन्दिवारदिं पृथिव्यायैश्वानरमृताय जातमग्निञ्जविदुं सम्राजमनिधिञ्जनानामासन्नावात्रं जनयन्तु देवा धूपमाघ्रापयामि सन्दर्शयामि धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि नैवेद्यं अमृतत्वाय देवते जातां च दृश्यमानाञ्च अमृते गत्वे प्रतिष्ठिता अदर्वभद्रं मे गोपाय रमन्नमयायुषे अदर्थायोषे अविदुर्नभद्रगुणाचतुर्यभुजान् मे गोपाय विराजोजे जलस्पदः अस्तानुराध्यान्मे एकेजर्वास्पदः कप्रदान् मे गोपाय एकदव्यानुवाचितः तानन्द्रियावदत्कुरु सर्वमाय रूपाश्रमः नक्षत्रं देवमिन्द्रियं गजमानां विचक्षणं अविराञ्जुहोदरः यस्य भान्तिरस्मयो यस्य केतवः यस्येमा विश्वा भुवनानि सर्वाः प्रबुद्धिगाभिरविसम्पदानः अग्निर्नो देवस्य विदधातु आकृष्टे नरसावर्तमानोऽग्रहण्येन हिरण्येन च विजारतेन देवो यादिभूना विपश्यन्नाग्रहण्यस्य गजते इमां सरसामुखरहुर्नानीति द्वादशादित्येन सदा भवति द्वादशमासा संवत्सरः संवत्सरमेवावरुन्धे मौञ्ची भवति ऊर्ध्वमेवावरुन्धे चित्तानक्षत्रं भवति चित्तं वारेतत्कर्म यदस्तमेधस्य वृद्धिः गोविन्द सम्राजित्य विराजित्यादना गृहे लक्ष्मीनाथत्रया मुखेतया भासकमुद्रितानि मानगं चेत्यादवे रागामध्यं पुरदं जगत् अभिप्रदनागये श्रियामा परिपादया गोविन्द
శ్రీవత్సాంబాయ కళ్యాణ శ్రీవేంకటనివాసాయ శ్రీనివాసాయ మంగళం కృపాద్యఖిల కళ్యాణ గుణరత్నైకరాజయే స్వామిదేవో మంగళం సప్తాశ్వరధమారూఢం ప్రచండం కశ్యపాత్మజం శ్వేతపద్మధరం దేవంతం సూర్యం ప్రణమామ్యహం శంఖచక్రగదాపాణే ద్వారకానిలయాచ్యుతా రక్షమాం శరణాగతం మంగళాశాసనపరే ముదాధారి ఆచార్యై సంప్రదాయాస్తు మంగళం రమారమణ గోవింద హిరణ్యపాత్రం మధో పూర్ణం దధాతి మధవ్యోసానే గదా బ్రహ్మణం ఏకదైవ యజమాన ఆయుస్తేజో దధాతి ఆపాలి పూర్వోక్త సంకల్పదేవం విశేష విశిష్టాయాం